तीज प्रार्थना। नमस्ते सदा वत्सले मातृभूमे, नमस्ते सदा वत्सले मातृभूमे, त्वया हिन्दुभूमे सुखं वर्धितोऽहम्, त्वया हिन्दुभूमे सुखं वर्धितोऽहम्, महामङ्गले पुण्यभूमे त्वदर्थे, महामङ्गले पुण्यभूमे तदर्थे, पतत्ते सकायो नमस्ते नमस्ते, पतते सकायो नमस्ते नमस्ते, प्रभो शक्तिमन् हिन्दुराष्ट्राङ्गभूता, प्रभो शक्तिमान् हिन्दुराष्ट्राङ्गभूता, इमे सादरं त्वां नमामो वयम्, इमे सादरं त्वां नमामो वयम्, तुरीयाय कार्याय बद्धाकटीयम्, त्वदीयाय कार्याय बद्धाकटीयम्, स्वाम् आशिषं देहि तत्पूर्तये, वामाशिषं देहि तत्पूर्तये, अजयाञ्च विश्वस्य देहि सशक्तिम्, अजयां च विश्वस्य देहि सशक्तिम्, सुशीलं जगत्वेन नम्रं भवेत्, सुशीलं जगत्वेन नम्रं भवेत्, सुतं चैव यत् कण्टकाकीर्णमार्गम्, श्रुतं चैव यत् कण्टकाकीर्णमार्गम्, वयं स्वीकृतं न शुभं कारयेत्, स्वयं श्रीकृतं नः सुखं कारयेत्, समुत्कर्षनिःश्रेयसस्यैकमुग्रम्, समुद्गार्षनिःश्रेयसस्यैकमूढम्, परं साधनं नाम वीरव्रतम्, परं साधनं नाम वीरव्रतम्, तदन्तस्फुरत्वक्षया ध्येयनिष्ठा, तदन्तास्वरस्तक्षया धैर्यनिष्ठा, तदन्तप्रजाग्रतीव्रानिशम्, दन्ताजागर्तु तीव्रानिशम्, विजत्री जनः संहता कार्यशक्तिर्, विजयत्री जनः